श्री गुरुभ्यो नमः। हरिः ॐ। शार्ङ्गधर संहितायां मध्यमखण्डः अथ स्वरसाध्यायः अथात स्वरसकल्कः क्वाथश्च हिमफाण्टकौ ज्ञेयाः कषायाः पञ्चैते लघवस्युर्यथोत्तरम् आहतात् तत्क्षणात् कृष्टात् द्रव्यात् क्षुण्णा समुद्धरेत् वस्त्रनिष्पीडितो यः स रसः स्वरस उच्यते कुडवं चूर्णितं द्रव्यं क्षिप्तं च द्विगुणे जले अहोरात्रं स्थितं तस्माद् भवेद्वारस उत्तमः आदाय शुष्कद्रव्यं वा स्वरसानामसंभवे जलेष्ठगुणिते साध्यं पादशिष्ठं च गृह्यते स्वरसस्य गुरुत्वाच्च फलमर्धं प्रयोजयेत् निशोषितं चाग्निसिद्धं फलमात्रं रसं पिबेत् प्रक्षेपप्रमाणं मधुश्वेतागुडं क्षाराञ्जीरकं लवणं तथा घृतं तैलं च चूर्णादीन् कोलमात्रान् रसे क्षिपेत् अमृतास्वरसः अमृताया रसक्षौद्रयुक्तः सर्वप्रमेहजित् हरिद्राचूर्णयुक्तो वा रसो धात्र्याः समाक्षिकः रक्तपित्तादिषु वासकादिस्वरसः वासकस्वरसपेयो मधुना रक्तपित्तजित् ज्वरकासक्षयहरः कामलाश्लेष्मपित्तः त्रिफलाया रसक्षौद्रयुक्तो दार्वीरसोऽथवा निम्बस्य वा गुडूच्या वा पीतो जयति कामलान् विषमज्वरे तुलसी द्रोणपुष्पी स्वरसौ पीतो मरिचचूर्णेन तुलसीपत्रजोरसः द्रोणपुष्पी रसो वापि निहन्ति विषमज्वरान् रक्तातिसारे जम्वादिस्वरसः जम्वाम्रामलकीनां च पल्लवोत्थो रसो जयेत् मध्वाज्यक्षीरसंयुक्तो रक्तातीसारमुल्बणम् बब्बूलस्योनाककुटजस्वरसाः स्थूलबब्बूलिकापत्ररसः पानान् व्यपोहति सर्वातिसारान् स्योनाककुटजत्वग्रसोऽथवा प्रतिश्याये आर्द्रकस्वरसः आर्द्रकस्वरसक्षौद्रयुक्तो वृषणवातनुत् श्वासकासारुचीर्हन्ति प्रतिश्यायं व्यपोहति पार्श्वादिशूलेषु बीजपूरस्वरसः बीजपूररसपानान् मधुक्षारयुतो जयेत् पार्श्वहृद्वस्तिशूलानि कोष्ठवायुं च दारुणम् पित्तशूले शतावरीस्वरसः शतावर्याश्च मधुना पित्तशूलहरोरसः निशाचूर्णयुतः कन्या रसप्लीहापचीहरः अथालम्बुषास्वरस अपच्यादौ अलम्बुषायाः स्वरस पीतो द्विपलमात्रया अपचीगण्डमालानां कामलायाश्च नाशनः मुण्डीस्वरसः सूर्यावर्तार्धशीर्षव्यथादौ रसो मुण्ड्याः सकोष्णो वा मरिचैरेव धूलितः जयेत् सप्तदिनाभ्यासात् सूर्यावर्तार्धभेदकौ अथोन्मादादौ ब्राह्म्यादिस्वरसः ब्राह्मी कूष्माण्डषड्ग्रन्था शङ्खिनी स्वरसाः पृथक् मधुकुष्ठयुताः पीताः सर्वोन्मादापहारिणः कोद्रवमदे कूष्माण्डस्वरसः कूष्माण्डकस्य स्वरसो गुडेन सह योजितः दुष्टकोद्रवसञ्जातमदं पानाद्यपोहति गाङ्गेरुकीस्वरसमाह वृणे खङ्गादिच्छिन्नगात्रस्य तत्कालं पूरितो वृणः गाङ्गेरुकीमूलरसैर्जायते गतवेदनः पुटपाकविधि पुटपाकस्य कल्कस्य स्वरसो गृह्यते यतः अतस्तु पुटपाकानां युक्तिरत्रोच्यते मया पुटपाकस्य मात्रेयं लेपस्याङ्गारवर्णता लेपं च द्व्यङ्गुलं स्थूलं
कुर्याद्व्यांगुष्टमात्रकं काश्मरीवटजं वादिपत्रैर्वेष्टनमुत्तमं फलमात्रो रसो ग्राह्यः कर्षमात्रं मधुक्षिपेत् कल्कचूर्णद्रवाद्यास्तु देयास्वरसवद्भुदैः कुटजपुटपाक अतिसारे तत्कालाकृष्टकुटजत्वचं तण्डुलवारिणा पिष्टां चतुष्फलमितां जम्बूपल्लववेष्टितां सूत्रेण बद्धां गोधूमपिष्टेन परिवेष्टितां लिप्तां च घनपङ्केन गोमयैर्वह्निना दहेत् अङ्गारवर्णां च मृदं दृष्ट्वा वह्ने समुद्धरेत् ततो रसं गृहीत्वा च शीतं क्षौद्रयुतं पिबेत् जयेत् सर्वानतिसारान् दुस्तरान् सुचिरोत्थितान् तण्डुलजलं खण्डितं तण्डुलफलं जलेष्टगुणिते क्षिपेत् भावयित्वा जलं ग्राह्यं देयं सर्वत्र कर्मसु अतिसारे अरलूपुटपाकः अरलूत्वकृतश्चैव पुटपाकोऽग्निदीपनः मधुमोचरसाभ्यां च युक्तः सर्वातिसारजित् सर्वातिसारे तित्तिरपुटपाकः न्यग्रोधादेश्च कल्केन पूरयेद्गौरतित्तिरेः निरन्नमुदरं सम्यक् पुटपाकेन तत्पचेत् तत्कल्कस्य रसक्षौद्रयुक्तः सर्वातिसारनुत् अतिसारविशेषे दाडिमीपुटपाक पुटपाकेन विपचेत् सुपक्वं दाडिमीफलं तद्रसो मधुसंयुक्तः सर्वातिसारनाशनः बीजपूरादिपुटपाकश्चर्द्यां बीजपूराम्रजम्बूनां पल्लवानिजटा पृथक् विपचेत् पुटपाकेन क्षौद्रयुक्तश्च तद्रसः छर्दिं निवारयेद्घोरां सर्वदोषसमुद्भवां रक्तपित्तादौ वासापुटपाकमाह पिष्टानां वृषपत्राणां पुटपाकरसो हिमः मधुयुक्तो जयेद्रक्तपित्तकासज्वरक्षयान् कण्टकारी पुटपाकः कासश्वासादौ पचेत् क्षुद्रां सपञ्चाङ्गां पुटपाकेन तद्रसः पिप्पलीचूर्णसंयुक्तः कासश्वासकफापहः विभीतकपुटपाकः कासादौ विभीतकफलं किञ्चित् घृतेनाभ्यज्य लेपयेत् गोधूमपिष्टेनाङ्गारैर्विपचेत् पुटपाकवत् ततः पक्वं समुद्धृत्य त्वचं तस्य मुखे क्षिपेत् कासश्वासप्रतिश्याय स्वरभङ्गाञ्जयेत्ततः शुण्ठीपुटपाक आमातिसारादौ चूर्णं किञ्चित् घृताभ्यक्तं शुण्ठ्या एरण्डजैर्दलैः वेष्टितं पुटपाकेन विपचेन्मन्दवह्निना तत उद्धृत्य तच्चूर्णं ग्राह्यं प्रातःसितान्वितं तेन यान्ति शमं पीडा आमातिसारसम्भवाः शुण्ठीपुटपाक आमवातादौ शुण्ठीकल्कं विनिक्षिप्य रसैरेरण्डमूलजैः विपचेत्पुटपाकेन तद्रसक्षौद्रसंयुतः आमवातसमुद्भूतां पीडां जयति दुस्तराम् सूरणपुटपाक अर्शोरोगे सौरणं कन्दमादाय पुटपाकेन पाचयेत् सतैललवणस्तस्य रसश्चार्षो विकारनुत् मृगशृङ्गपुटपाकः शूलादौ शरावसंपुटे दग्धं शृङ्गं हरिणजं पिबेत् कव्येन सर्पिशायुक्तं हृत्शूलं नाशयेद्ध्रुवम् इति श्रीशार्ङ्गधरसंहितायां चिकित्सास्थाने स्वरसादिकल्पनाध्यायः